अन्नपूर्णास्तोत्रं नित्यानन्दकरीबराभयकरि सौन्दर्यरत्नाकरि सौन्दर्यरत्नाकरी प्रत्यक्ष प्रत्यक्षमाहेश्वरी प्रालेयाचलवंशपावनकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरि मातान्नपूर्णेश्वरि नानारत्नविचित्रभूषणकरि हेमाम्बराडम्बरि मुक्ताहारविलम्बमानविलसत्वक्षोजकुम्भान्तरि काश्मीरा गुरुवासिताङ्गुरुचिरे काशीपुराधीश्वरि भिक्षां देहि कृपावलम्बनकरि मातान्नपूर्णेश्वरि योगानन्दकरी करी धर्मार्थनिष्ठाकरी चन्द्रार्कानलभासमानलहरि त्रैलोक्यरक्षा करि सर्वैश्वर्य समस्तवाङ्क्षतकरि भिक्षां देहि कृपावलम्बनकरि मातान्नपूर्णेश्वरि कैलासाचलकन्दरालय गौरी उमाशङ्करि कौमारि निगमार्थगोचर करि ओङ्कार बीजाक्षरि मोक्षद्वारकपाटपाटन का करि काशीपुराधीश्वरि भिक्षां देहि कृपावलम्बन करि मातान्नपूर्णेश्वरि दृश्यादृश्यविभूतिवाहन करि ब्रह्माण्डभाण्डोदरि लीलानाटकशुत्रभेदन करि विज्ञानदीपाङ्कुरि प्रसादनकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरि मातान्नपूर्णेश्वरि उर्वी सर्वजनेश्वरि भगवति मातान्नपूर्णेश्वरि वेणीनीलसमानकुन्तलहरि नित्यान्नदानेश्वरि सर्वानन्दकरि सदाशुभकरि काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरि मातान्नपूर्णेश्वरि वैणी नीलसमानकुन्तलहरि नित्यान्नदानेश्वरि सदा शुभकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरि मातान्नपूर्णेश्वरि आदिक्षान्तसमस्तवर्णनकरि शम्भोस्त्रिभावाकरि काश्मीरात्रिजलेश्वरि त्रिलहरि नित्याङ्कुरा शरवरि कामाकांक्षकरी जनोदयकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरि मातान्नपूर्णेश्वरि देवी सर्वविचित्ररत्नरचिता दाक्षायणी सुन्दरि वामं स्वादुपयोधरप्रियकरि सौभाग्यमाहेश्वरि भक्ताभीष्टकरि सदा शुभकरी काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरि मातान्नपूर्णेश्वरि चन्द्रार्कानलकोटिकोटिसदृशा चन्द्रांशुबिम्बाधरि चन्द्रार्काग्निसमानकुन्तलहरि चन्द्रार्कवर्णेश्वरि मालापुस्तकपाससाङ्कुशधरि काशीपुराधीश्वरी भिक्षां देहि कृपावलम्बनकरि मातान्नपूर्णेश्वरि छत्रत्राणकरी महाभवकरी माता कृपासागरी साक्षान्मोक्षकरि सदा शिवकरि विश्वेश्वरश्रीधरि दक्षाक्रन्दकरि निरामय करि काशीपुराधीश्वरि भिक्षां देहि कृपावलम्बनकरि मातान्नपूर्णेश्वरि अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थम् भिक्षां देहि च पार्वती माता च पार्वती देवी पिता देवो महेश्वरः बान्धवाः शिवभक्ताश्च स्वदेशो भुवनत्रयं श्रीमत्परिहंस परिभ्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ अन्नपूर्णास्तोत्रं सम्पूर्णम्